इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दीपकः सौलङ्की। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य रशिया देशस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्यनेन सह रशिया यूक्रेनयोर्मध्ये प्रवर्तमानं संघर्षम् अधिकृत्य संवादः कृतः। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः ब्राजील देशस्य G20 समूहस्य अध्यक्षतायै भारतस्य पूर्णसहयोगं समाश्वासितवान्। कोलकातानगरे नबन्ना अभिजन जनयात्रायाः अवधौ आरक्षिबलानां प्रदर्शनकारी छात्राणां च मध्ये संघर्षः सञ्जातः इति सूचना प्राप्ता। सर्वोच्च न्यायालयेन दिल्ली राज्ये कथिते मद्यनीति प्रकरणे संबन्धिते भ्रष्टाचार धनशोधन प्रकरणे भारत राष्ट्र समिति इत्यस्य दलस्य नेत्री के कवितायै कारावास मुक्ताज्ञा प्रदत्ता। जम्मू कश्मीर केन्द्रशासित प्रदेशे विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कनम् अद्य सायङ्काले सम्पन्नं भविष्यति। भारतीय पैरालम्पिक क्रीडकाः इत्येतेषां 84 सदस्यानां दलं श्वः समारभ्य पेरिस नगरे आयोक्ष्यमाणासु क्रीडासु पदकानि विजेतुं तत्पराः सज्जाः च सन्ति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य रशिया देशस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्यनेन सह रशिया यूक्रेनयोर्मध्ये प्रवर्तमानं संघर्षम् अधिकृत्य संवादः कृतः। दूरभाषामाध्यमेन जाते अस्मिन् संवादे भारत रशिया देशयोः मध्ये सामरिक सहभागित्वम् इतोपि सुदृढं कर्तुम् उपायाः चर्चिताः। सामाजिक सन्देशपटले प्रधानमन्त्री अलिखत् यत् सः श्री पुतिन वर्येण सह द्विपक्षीय सम्बन्धान् सुदृढं कर्तुं स्वस्य अनुभवम् अपि च सद्य एव जातस्य यूक्रेन देशस्य यात्रावृत्तं चर्चितवान्। प्रधानमन्त्रिणा रूस यूक्रेनयोः मध्ये प्रवर्तमान द्वन्द्वस्य शान्तियुत समाधानाय भारतस्य प्रतिबद्धता पुनरुच्चारिता। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः ब्राजील देशस्य G20 समूहस्य अध्यक्षतायै भारतस्य पूर्णसहयोगं समाश्वासितवान्। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अथ ब्राजील देशस्य विदेशमन्त्री मौरो वियेरा अद्य नवदिल्ल्यां नवसंख्यकस्य भारत ब्राजील संयुक्त आयोगस्य उपवेशनस्य सह आध्यक्षत्वं कुर्वन्नासीत्। उपवेशनात् पूर्वं डॉ जयशंकरः उक्तवान् यत् अस्मिन् अवसरे सकारात्मकायाः चर्चायाः महती संभावना वर्तते। मन्त्रिद्वयं भारतस्य अध्यक्षतायां सम्पन्नस्य गतवर्षस्य शिखर सम्मेलनस्य G20 इत्यस्य मुख्योपलब्धयः वरिवर्धनाय चर्चां विधास्यति। वर्तमान समये ब्राजील देशं G20 समूहस्य अध्यक्षत्वं विदधाति। ऐषमः वर्षस्य नवंबर मासस्य 18तः 19 दिनाङ्कं पर्यन्तं G20 शिखर सम्मेलनस्य आयोजनं रियो डी जेनेरो नगरे भविष्यति। भारत ब्राजील देशौ पारस्परिक मूल्येषु बहुआयामी सम्बन्धानाम् आदान प्रदानं कुरुतः। विदेश मन्त्रालयानुसारं ब्राजील देशस्य विदेशमन्त्री वेरा वर्यस्य एषा यात्रा षडाधिक-द्विसहस्रतमे वर्षे संस्थापिते रणनीतिक सहयोगम् इतोपि सशक्तं करणाय सुअवसरं प्रददाति इति। श्री वियरायाः एषा यात्रा द्विपाक्षिकेषु सम्बन्धेषु क्षेत्रीय विषयेषु विभिन्नेषु क्षेत्रेषु च बहुपाक्षिकपटलेषु भारत ब्राजीलयोः मध्ये सहयोगस्य नूतन सम्भावनानां गवेषणाय अवसरं प्रददाति। विदेश मन्त्रालयस्य उच्चस्तरीय प्रतिनिधिदलं द्वीपसमूहे विकास सहयोग परियोजनानां प्रगतिं समीक्षितुं मालदीव देशे अस्ति। विदेश सचिवः वित्त परामर्शदः च अनुराग अग्रवालः इत्यस्य नेतृत्वे प्रतिनिधिदलेन मालदीव देशस्य मन्त्रिभिः सर्वकारस्य वरिष्ठैः अधिकारिभिः सह सार्थकं संवादः आचारितः। प्रतिनिधिमण्डलेन स्थलदर्शनं विधाय भारतीय परियोजनानां प्रगतिः अपि समीक्षिता। प्रतिनिधिदलं श्वः यावत् मालदीव देशे अस्ति।
संस्कृतवार्तायाः संस्करणमिदम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। कोलकातानगरे छात्रसङ्घटनानि नबन्ना अभियानस्य जनसभां कर्तुं दृढसङ्कल्पिताः दृश्यन्ते। आरक्षके अनुमतिः न प्रदत्ता आसीत्, तदापि पश्चिमबङ्गस्य छात्रसमाजः संग्रामी जोथा मञ्चः च इति छात्रसङ्घटनेन द्वयेन आरक्षकाणाम् अनुमतिं विना एव सभायाः आयोजनस्य उद्घोषणा कृता अस्ति। एतानि संघटनानि आर्जी कर चिकित्सा महाविद्यालयस्य चिकित्सालयस्य च चिकित्सकया सह जाते कथित दुष्कर्म हत्या प्रकरणे मुख्यमन्त्रिणः ममता बनर्जी इत्यस्याः त्यागपत्रम् अयाचन्। विश्वसनीयसूत्रैः सूचना प्रदत्ता यत् जनसभायाः समये अराजकतत्त्वानि उपद्रवं, हिंसाम्, अव्यवस्थां च समुत्पादयिष्यन्ति इति पश्चिमबङ्गालस्य आरक्षकैः प्रतिपादितम्। राज्यसर्वकारेण पूर्वमेव BNSS इत्यस्य 63 इति धारायाः अन्तर्गतं नबन्ना इत्यस्य समीपे निषेधात्मक आज्ञा प्रावर्तिताः सन्ति। 5 वा अधिकानां जनानां परस्परं समागम निषिद्धम् अस्ति। कोलकाता नगरस्य वीथिषु 6,000 आरक्षकाः नियोजिताः वर्तन्ते। विधिव्यवस्थायाः रक्षणार्थं 19 स्थानेषु अवरोधकानि स्थापितानि सन्ति। अस्मिन् क्षेत्रे आहत्य 26 आरक्षकोपायुक्ता नियोजिताः सन्ति। अनेकाभिः शिक्षणसंस्थाभिः अद्य अवकाशः समुद्घोषितः। राज्यपाल CV आनन्दबोसः जनसभायाः दमनार्थं बलप्रयोगं न कर्तुं राज्यसर्वकाराय आदेशं दत्तवान्। सर्वोच्चन्यायालयेन दिल्लीराज्ये कथिते मद्यनीति प्रकरणे संबंधिते भ्रष्टाचार धनशोधन प्रकरणे भारतराष्ट्रसमिति इत्यस्य दलस्य नेत्री के कवितायै कारावासमुक्ताज्ञा प्रदत्ता। जम्मूकश्मीर केन्द्रशासित प्रदेशे विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कनम् अद्य सम्पन्नं भविष्यति। प्रदेशे प्रथमचरणे 6 जनपदानां 24 आसनेषु सितम्बर मासस्य 18 दिनाङ्के मतदानं भविष्यति। नामाङ्कनपत्राणां परिपरीक्षा श्वः भविष्यति। प्रदेशे अन्यानां द्विचरणानां मतदानं सितम्बर मासस्य 25 दिनाङ्के अथ अक्टूबर मासस्य 1 दिनाङ्के भविष्यति। निर्वाचनस्य परिणामानि अक्टूबर मासस्य 4 दिनाङ्के प्रसारितानि भविष्यन्ति। भारतीय जनता पार्टी इति दलं सितम्बर मासस्य 2 दिनाङ्कात् आरभ्य सदस्यता अभियानं समारप्स्यति। अद्य नवदिल्ल्यां प्रसारमाध्यमेन सम्बोधयन् भाजपादलस्य महासचिवः विनोद तावडे इत्येषः अवदत् यत् सर्वैः विद्यमानसदस्यैः स्वसदस्यतायाः नवीकरणं पुनरपेक्ष्यते इति। भारतीय ऋतुविज्ञान विभागेन राजस्थानराज्योपरि निर्मिते अतिनिम्नवायुदाब केन्द्रस्य कारणेन अद्य नैकेषु जनपदेषु भीषणवृष्टेः आशङ्कायै रक्तवर्णा सञ्चेतता प्रसारिता। अद्य दक्षिण राजस्थानस्य केषुचित् स्थानेषु अतिभीषणवृष्टेः अनुमानमपि प्रसारितम्। भारतीय पैरालम्पिक क्रीडकाः इत्येतेषां 64 सदस्यानां दलं श्वः समारभ्य पेरिस् नगरे आयोक्ष्यमाणासु क्रीडासु पदकानि विजेतुं तत्पराः सज्जाः च सन्ति। अद्य पर्यन्तं पैरालम्पिक क्रीडायां प्रेषितम् इदं भारतस्य बृहत्तमं दलम् अस्ति। 1961-तमे वर्षे टोक्यो पैरालम्पिक क्रीडायां भारतं 5 सुवर्णपदकानि समेत्य 19 पदकानि प्राप्य अग्रश्रेणीसु 24तमं स्थानम् अवाप्नोत् इति वार्ताः।